इन्द्रो वृद्धशर्वाः स्वस्ति नः पूषा धीमहि धियो यो नः प्रचोदयात् भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। मंगलम पुंडरीकाक्षाय मंगलाय तनोहरि शिवे सर्वार्थ सार्धिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अविस्मिता सिद्धार्थं पूजितो यासुरासुरे सर्वविघ्नहरः तस्मै गणाधिपतये नमः। ओम स्वस्ति न इंद्रो वृद्धशर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रीकादश्वा मारुतः वृष्णिमातरः शुभं जावानो विदते कुजग्मयः अग्निर्जीवा मानवः शूरचक्षुषो विश्वेनो देवाय वसागमन्ये भद्रं कर्णेभिः शृणुयाम देवा भद्रं पक्षेमाच्छवेजयत्राः स्थिरैरङ्गे तुष्टो वाग्गं सस्तनो विर्वशेम हि देवहितं यदायुः सतमिन्नु शरदो अन्तिदेवा जत्रा न शक्रा जरसन्तनुन्नामः।